वृंदायै तुलसीदेव्यै प्रियायै केशवस्य च विष्णुभक्तिप्रदे देवि सत्यवत्यै नमो नमः। वृंदायै तुलसीदेव्यै प्रियायै केशवस्य च विष्णुभक्तिप्रदे देवि सत्यवत्यै नमो नमः। वृंदायै तुलसीदेव्यै प्रियायै केशवस्य च विष्णुभक्तिप्रदे देवि सत्यवत्यै नमो नमः। यानि कानि च पापानि ब्रह्महत्यादिकानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे। यानि कानि च पापानि ब्रह्महत्यादिकानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे। यानि कानि च पापानि ब्रह्महत्यादिकानि च तानि तानि प्रणश्यन्ति प्रदक्षिण पदे पदे।